नमामि वरदे देवी मुण्डमाला विभूषणे रक्तधारा समाकीर्णे करकाञ्ची विभूषिते सर्वविघ्न हरे काली नमस्ते भैरव प्रिये नमस्ते दक्षिणामूर्ते काली त्रिपुर भैरवी भिन्नाञ्जन चय प्राख्ये प्रवीणा शवसंस्थिते गलत्सनितधाराभि स्मेरानन सरोरुहे पीनोन्नत कुचद्वन्द्वे नमस्ते घोर दक्षिणे आरक्तमुख शान्ताभीर नेत्रालीभीर विराजिते शवद्वय कृतोत्तंसे नमस्ते मदविहले पञ्चासन मुण्डघटितमाला लोहित लोहिते नानामणि विशोभाद्ये नमस्ते ब्रह्म सेविते सवास्थिकृत केयूर शङ्ख।